नारायणीयं 63வது दशकं गिरिधारी ददृशिरे किल तत्क्षणमक्षत तनितजृम्भितकम्पितदिक्तटाः सुषमया भवदङ्गतुलां गताः व्रजपदोपरि वारिधरा स्वया विपुलकरकमिश्रैः तोयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजितशृण्वन् मा विभीदेत्यबाणीः कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः विहितमिह सवृन्द्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी देव गोवर्धनाद्रिं वरितम् उदमुमूलो मूलतो बालदोर्भ्यां तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् शिखतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुगोपानतस्तात् उपनिदददत्ताः हस्तपद्मेन शैलं भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सविधमिलितधेनु रेखहस्तेन कण्डु यति सति पशुपालाः तोषमैषन्त सर्वे अतिमहान् गिरिरेश तु वामके करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलं इति त्वदवलोकभिरागतिगोपकैः अहह दार्ष्ट्यममुष्यकवटोर्गिरिं व्यतितबाहुरसा वररोपयेत् इति हरिस्वै बद्धविगर्हणो दिवससप्तकमुग्रमवर्षयत् अचलति त्वयि देवपदात् पदं गलितसर्वजले च गणोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितदीसमुपाद्रवत् सममुपेयुषि वर्षभरे तदा पशुपदेनुकुले च विनिर्गते भुवि विभो समुपाहितभूधरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव कश्रमः इति नुतस्तृदशै कमलापते गुरुपुरालय पालय मां गदात्। गुरुवायूरप्प शरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।